आतः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च मञ्चान् अभियैषि गते नन्दगोपेऽपि हर्म्यं कंसे सौधाधिरूढे त्वमपि सहबलः सानुगच्चारुवेषो रङ्गद्वारं गतो भूः कुपित कुवलया पीड नागावलीढं पापिष्टापेहि मार्गात् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रणोदात् अधिगजवजुषा हस्तिनागृह्यमानः केलीमुक्तोत गोपीकुचकलशशिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयदास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासि हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनः एव धावन् गजेन्द्रं क्रीडन्नाबात्य भूमौ पुनरभिपततः तस्य दन्तं स जीवं मूलादुन्मूल्य तन्मूलगमहितमहा मौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिः ललितविरचितं राधिकायै दिशेति गृह्णानं दन्तमंसे युतमतहलिना रङ्गमङ्गाविशन्तं त्वां मङ्गल्याङ्गभङ्गीरभसहृत मनोलोचना वीक्षलोकाः हंहो धन्योऽनुनन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो धन्येक्षणा स्मः स्त्रीजगति वयमेवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्रप्रकाशं गोपेषु त्वं व्यलासीः न खलु बहुजनैः तावदावेतितो भूः दृष्ट्वा दत्त्वा तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दाविपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरस्तदनुनृपगिरा मुष्टिको मुष्टिशाली त्वां रामञ्चाभिभेदे जडजडितिमितो मुष्टिपादादिरुक्षम् उत्पादापादनाकर्षण विविधरणान्यासतां तत्र चित्रं मृत्यो प्रागेव मल्लप्रभुरगमदयं भूरिशो बन्धमोक्षान् हादिक्कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाणे तदानीं चाणूरं तं करोद्ब्राह्मणविगलदसुं पोथयामासितोर्व्या पिष्टो भून् मुष्टिकोऽपि द्रुतमतहलिना नष्टशिष्टैर्दधावे कंसः संवार्य तूर्यं कलमधिरविदन् कार्यमार्यान् पितृंस्तान् आहन्तुं व्याप्तमूर्तेः तव च समशिषद् दूरमुत्सारणाय रुष्टो दुष्टोतिभिस्त्वं गरुड इव गिरिं मञ्चन्नुदञ्चत् खड्गव्यावल्ग दुःसङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिं सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमपि भिया त्वद्गदात्मा सबेजे सायुज्यं त्वद्वदोत्था परमपरमियं
वासनाकालनेमेः तद्भ्रातॄनष्टपिष्ट्वा द्रुतमतपितरो सन्नमन्नुग्रसेनं कृत्वा राजानामुच्चैः यदुकुलमखिलं मोदयन् कामदानैः भक्तानाम् उत्तमञ्जोद्धवममरगुरो आप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।